ह्रीङ्कारासनगर्भितानलशिखाम् सौः क्लीं कलां बिभ्रतीं सौवर्णाम्बरधारिणीं वरसुधा धौतां त्रिनेत्रोज्ज्वलाम् वन्दे पुस्तकपाशमङ्कुशधरां प्रग्भूषितामुज्ज्वलां त्वां गौरीं त्रिपुरां परात्परकलां श्रीचक्रसञ्चारिणीम्। ॐ अस्य श्रीशुद्धशक्तिमाला महामन्त्रस्य उपस्थेन्द्रियाधिष्ठायी वरुणादित्यऋषिः दैवी गायत्री छन्दः सात्विकककारभट्टारकपीठस्थितमहाकामीश्वराङ्कनिलया महाकामीश्वरी श्रीललिता परा भट्टारिका देवता। ऐं बीजं क्लीं शक्तिः सौः कीलकं मम खड्गसिद्ध्यर्थे जपे विनियोगः। ऐं अङ्गुष्ठाभ्यां नमः क्लीं तज्जनीभ्यां नमः सौः मध्यमाभ्यां नमः सौः अनामिकाभ्यां नमः क्लीं कनिष्ठिकाभ्यां नमः ऐं करतलकरपृष्ठाभ्यां नमः। ऐं हृदयाय नमः क्लीं शिरसे स्वाहा सौः शिखायै वषट् सौः कवचाय हुं क्लीं नेत्रत्रयाय वौ षट् ऐं अस्त्राय फट् भूः भुवः सुवः ॐ इति दिग्बन्धः। ध्यानं तादृशं खड्गमाप्नोति येन हस्तस्थितेन वै अष्टादशमाद्वीपा सम्राट् भोक्ता भविष्यति। आरक्ताभां त्रिनेत्राम् अरुणवसनां रत्नदाटङ्करम्याम् अस्ताम्बोजैस्य पाशाङ्कुश मदनदनुत्सायिकैर्विस्फुरन्तीम् आपीनोत्तुङ्गवक्षोरुह कलतरुटक्तारहारोज्ज्वलाङ्गीम् ध्यायेदम्बोरुहस्ताम् अरुणवसनाम् ईश्वरीम् ईश्वराणाम् नमित्यादि पञ्चपूजाम् कुर्यात् यथाशक्तिमूलमन्त्रम् जपेत्। ऐं क्लीं सौः सौः क्लीं ऐं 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 ऐं क्लीं सौः सौः क्लीं ऐं। ॐ नमः त्रिपुरसुन्दरी हृदयदेवी शिरोदेवी शिखादेवी कवचदेवी नेत्रदेवी अस्त्रदेवी कामेश्वरी भगमालिनी नित्यक्लिन्ने भेरुण्डे वह्निवासिनि महावज्रेश्वरि शिवदूती त्वरिते कुलसुन्दरी नित्ये नीलपताके विजये सर्वमङ्गले ज्वालामालिनि चित्रे महानित्ये परमेश्वर परमेश्वरी मित्रेशमयि षष्ठीशमयि उड्डीशमयि चर्यानाथमयि लोपामुद्रामयि अगस्त्यमयि कालतापनमयि धर्माचार्यमयि मुक्तकेशीश्वरमयि दीपकलानाथमयि विष्णुदेवमयि प्रभाकरदेवमयि तेजोदेवमयि मनोजदेवमयि कल्याणदेवमयि वासुदेवमयि रत्नदेवमयि श्रीरामानन्दमयि अणिमासिद्धे लघिमासिद्धे गरिमासिद्धे महिमासिद्धे ईसित्वसिद्धे वसित्वसिद्धे प्राकाम्यसिद्धे मुक्तिसिद्धे इच्छासिद्धे प्राप्तिसिद्धे सर्वकामसिद्धे ब्राह्मी माहेश्वरी कौमारी वैष्णवी वाराही माहेन्द्री चामुण्डे महालक्ष्मी सर्वसंक्षोभिणी सर्वविद्राविणी सर्वाकर्षिणी सर्ववशङ्करी सर्वोन्मादिनी सर्वमहाङ्कुशे सर्वखेचरी सर्वबीजे सर्वयोने सर्वत्रिखण्डे त्रैलोक्यमोहनचक्रस्वामिनि प्रकटयोगिनी कामाकर्षिणी बुद्ध्याकर्षिणी अहङ्काराकर्षिणी शब्दाकर्षिणी स्पर्शाकर्षिणी रूपाकर्षिणी रसाकर्षिणी गन्धाकर्षिणी चित्ताकर्षिणी धैर्याकर्षिणी स्मृत्याकर्षिणी नामाकर्षिणी बीजाकर्षिणी आत्माकर्षिणी अमृताकर्षिणी शरीराकर्षिणी सर्वासा परिपूरकचक्रस्वामिनि गुप्तयोगिनी अनङ्गकुसुमे अनङ्गमेखले अनङ्गमदने अनङ्गमदनातुरे
अनङ्गरेखे अनङ्गवेगिनि अनङ्गाङ्कुशे अनङ्गमालिनि सर्वसंक्षोभणचक्रस्वामिनि गुप्तधरयोगिनि सर्वसंक्षोभिणि सर्वविद्राविणि सर्वाकर्षिणि सर्वाह्लादिनि सर्वसम्मोहिनि सर्वस्थम्भिनि सर्वजृम्भिणि सर्ववशङ्करि सर्वरञ्जनि सर्वोन्मादिनि सर्वार्थसाधिके सर्वसम्पत्तिपूरणि सर्वमन्त्रमयि सर्वद्वन्द्वक्षयङ्करि सर्वसौभाग्यदायकचक्रस्वामिनि सम्प्रदाययोगिनि सर्वसिद्धिप्रदे सर्वसम्पत्प्रदे सर्वप्रियङ्करि सर्वमङ्गलकारिणि सर्वकामप्रदे सर्वदुःखविमोचनि सर्वमृत्युप्रशमनि सर्वविघ्ननिवारिणि सर्वाङ्गसुन्दरि सर्वसौभाग्यदायिनि सर्वार्थसाधकचक्रस्वामिनि उडोत्तीर्णयोगिनि सर्वज्ञे सर्वशक्ते सर्वैश्वर्यप्रदायिनि सर्वज्ञानमयि सर्वव्याधिविनाशिनि सर्वाधारस्वरूपे सर्वपापहरे सर्वानन्दमयि सर्वरक्षास्वरूपिणि सर्व ईप्सितफलप्रदे सर्वरक्षाकरचक्रस्वामिनि निगर्भयोगिनि वसिनि कामेश्वरि मोदिनि विमले अरुणे जयिनि सर्वेश्वरि कौडिनि सर्वरोगहरचक्रस्वामिनि रहस्ययोगिनि वाणिनि चापिनि पाशिनि अंकुशिनि महाकामेश्वरि महावज्रेश्वरि महाभगमालिनि सर्वसिद्धिप्रदचक्रस्वामिनि अतिरहस्ययोगिनि श्री श्री महाभट्टारिके सर्वानन्दमय चक्रस्वामिनि परापररहस्ययोगिनि त्रिपुरे त्रिपुरेशी त्रिपुरसुन्दरि त्रिपुरवासिनि त्रिपुराश्री त्रिपुरमालिनि त्रिपुरासिद्धे त्रिपुराम्बा महात्रिपुरसुन्दरि महामाहेश्वरि महामहाराज्ञि महामहाशक्ते महामहागुप्ते महामहान्यप्ते महामहानन्दे महामहास्कन्दे महामहाशये महामहाश्रीचक्रनगरसाम्राज्ञि नमस्ते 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 नमो नमः।